भासते तया माम अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमां भस्मदाचार्य पर्यंतं वंदे गुरु परंपरां। सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः जेषां महता प्रयासेन संपूर्णे विश्वे अद्य भारतस्य काचित् ज्ञान गंगाधारा प्रवहति। अत्र व्यासश्री परिवारस्य सर्वे सदस्याः भारतीय ज्ञानधारायाः विशेषतः संस्कृत शास्त्राणां सुरक्षायै यः अभिनव प्रयासः स्वीकृतः तस्तु प्रायशः भारतीय संस्कृत भाषा विद्भिः एव सदा सर्वदा प्रशंसितः भवति। अद्य एतादृशं राज्यं नास्ति यत्र व्यासश्री परिवारस्य इयं ज्ञान गंगाधारा न प्रवहति, न केवलं भारतवर्षे अपि तु विश्वे। इदानीं तु अस्माकं द्वितीया यात्रा प्रारब्धा यत्र काव्यानां चर्चा भवति। काव्यानां चर्चा नाम पारंपरिकदृष्ट्या चर्चा, पुनश्च प्रधानमंत्री मोदी महोदयेन यत् जय अनुसंधानम्, अस्माकं तु अध्यक्षपादेन उक्तं जय व्यासायनम् इति। अतएव तमेव आधारीकृत्य इदानीं व्यासश्री ज्ञानगंगायाः यात्रा प्रचलति, व्यासश्री ज्ञानदीपस्य अपि प्रज्वालनं भवति। अद्य अस्माकं तु विषयः अस्ति नैषधीय चरिते गवेषणधारा। वयं सर्वे जानीमः नैषधं विद्वत् औषधं विषयेस्मिन् आचार्यः वदिष्यन्ति। अद्य तु अस्माभिः सह संयुक्ताः सन्ति आचार्यः हरेकृष्ण मेहर महोदयः, येषां गवेषणा एव काशी हिंदू विश्वविद्यालये नैषधीयस्य उपरि जातम्। अपि च अस्माभिः सह संयुक्ताः सन्ति मान्य युवत्यः गवेषिकाः अध्यापिकाः डॉक्टर सुनेली देई महोदयः। कार्यक्रमं संयोजयितुम् अस्माभिः सह संयुक्ताः सन्ति गुजरात देशीयः साक्षात् सरस्वती तुल्याः कोकिलकंठ कंठाप्ताः अस्माकं भगिनी प्रीति पुजारा महोदया। अद्य अध्यक्षं वक्षन्ति अस्माकं प्रियतमः आचार्यः, वस्तुतः द्वितीयं नैषधम् एव कर्तुं ये प्रभवन्ति तादृशः विद्वांसः अस्माकं गुरवाचार्य हरिकृष्ण सरस्वती महोदय स्वागत भाषणार्थम् अस्माभिः संयुक्ताः सन्ति। भारतस्य लब्ध प्रतिष्ठाः कवयः योगशास्त्रविदः आचार्य प्रमोद चंद्र मिश्र महोदयः मन्याः। इमे तु अस्माकं प्रमुखाः विद्वांसः, किन्तु श्रोतृणां मध्ये ये सन्ति गुजरात प्रदेशः जोगिनी व्यास महोदयः, दिल्लीतः धनंजय महोदयः, अस्माकं केरलतः नारायण महोदयः, आसामतः रुणिमा महोदयः, तिरुपतितः दुर्गाशरण रथ महोदयः, ज्ञानरंजन पंडा महोदयः, अन्येपि बहवः विद्वांसः अत्र संयुक्ताः सन्ति। वयं तु आनन्दिताः संस्कृत साहित्यस्य प्रचारे प्रसारे सम्पूर्णे भारते, सम्पूर्णं भारतम् एकमेव भारतम् अस्माकं तु प्रतिभानुवासरे वयं तु ज्ञातुं पारयामः एकता रक्षा शास्त्राणां प्रचारश्च। अस्तु इदानीम् अहं तावत् अनुरुन्धे दुर्गाशरण रथ महोदयाः सन्ति, ते तु मङ्गलवाक्यम् उपस्थापयिष्यन्ति। कार्यक्रमं संयोजनार्थम् अस्माभिः सह सन्नद्धाः सन्ति भगिनी प्रीति पुजारा महोदय। अहं पुजारा महोदयाम् अनुरोधं करोमि यत् आचार्य कृपया कार्यक्रमं सञ्चालयन्तु। धन्यवादः। मम रवः श्रूयते वा? श्रूयते श्रूयते उचित। संस्कृत संरक्षणाय कटिबद्धेभ्यः कार्यक्रमस्य सूत्रधारेभ्यः षडङ्गीवर्येभ्यः धन्यवादः समर्प्यन्ते। संस्कृतं ये प्रशंसन्ति ये च संशन्ति संस्कृतिं स्वदेशं ये च संशन्ति धन्यं जीवन्ति ते नरः। संस्कृतं संस्कृतिं च रक्षमाणा गीर्वाण भारती समुपासकाः धन्यः वयं संस्कृत अनुरागिणः। धन्योयं व्यासश्री मञ्चो यत्र शुभ्रवसना देवी शारदा हसन्ति नटन्ति रमन्ति सर्वदेव विबुध जन मनांसि समाकर्षते।
कदा शास्त्रार्थ सभा स्वरूपा, कदा कवि कोकिल कंठे कविता कामिनी स्वरूपा, कदा विशिष्ट व्याख्यान मालायां विद्वद्वराणां कंठहार स्वरूपा, रमणी शारदा नितराम विलसती व्यासश्री मंचे। मान्यः वस्तुतः इयं रमणी शारदा व्यासश्री परिवारस्य विद्वद्वरैः कविवरैश्च सुधीगणैः बहु लालिता पालिता वर्तते, नितनव शृंगारैश्च समलंकृता वर्तते। सुरति पद्यमेकं मालिनी छंदसि विबुध जनमनांसि ज्ञानदाशुभ्र सारा नितनव शृंगारैर् मोहयन्तीव रामा, कवि कर कमलाभ्याम लालिता पालितेयम्, जयतु जयतु देवी भारती व्यास मंचे, जयतु जयतु देवी भारती व्यास मंचे। सर्वदा जयतु देवी शारदा व्यासश्री मंचे इत्येव कामनया सह प्रारभ्यते कार्यक्रम। अधुना व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्रम ओडिशा द्वारा प्रायोजितस्य शतकाव्य व्याख्यानस्य श्रृंखलायाम् उपस्थितानां समेषां भावप्रसूनैः अहम् प्रीति पूजारा हार्दं स्वागतं व्याहरामि। परमादरणीयः आचार्यः प्रमोद चंद्र मिश्रवर्यः, सभापति महोदयः गुरुकल्पः, आचार्यः हरे कृष्ण शतपथीवर्यः, आचार्यः हरे कृष्ण मेहर महाभागः, अद्य दिनस्य विशिष्ट वक्त्र्य सुनेली देई महाभागः, सुदक्षः संयोजकः बुद्धेश्वर महाभागः, एवं अस्माभिः साकम् आभासीय पटले ये श्रोतारः संस्कृत अनुरागिणः छात्रः गवेषकः अध्यापकाश्च संयुक्ताः सन्ति, तेषां सर्वेषां व्यासश्री परिवारस्य पक्षतः भूयो भूयो हार्दम् अभिवादनं स्वागतं च करोमि। कार्यक्रमस्य प्रारम्भं वयं करिष्यामः। अस्माकं महनीया भास्वरा परम्परा वर्तते यत् कस्यापि मंगलकार्यस्य प्रारम्भं प्रार्थनया मंगलाचरणेन वा भवति। तां परम्परामनुसृत्य आदौ तावत् वैदिकं मंगलाचरणम् आचरितुं प्रार्थ्यन्ते तिरुपतिया डॉक्टर दुर्गाशरण प्रथमः भागः। दुर्गाशरण जी। श्री गुरुभ्यो नमः। हरिः ओम्। समिन्द्रनो मनसानेषु हिस्सग्नो सूरिभिर्मघवंसग्स्वस्या सम्ब्रह्मणा देवक्रूतं यदस्ति सन्देवानाग्नो सुमतौ यज्ञानां संवर्चो सापयो सा सन्तनूभिरगन्महिमनोसा सग्नो शिवेन त्वष्टा सुदत्रो विदौ धातुरायो नो मार्श्रुत नवो यद विनिष्टम् धाता प्रजापौतर्निधिपादि सग्गोरराणो यतो मानाय द्रवीणं ददातु, पुनस्तवादित्या रुद्रावसौ वस्समिन्दताम्बरब्रह्माणो वसुनीथयज्ञैः घृते यस्व सत्पास्सन्तु यजौ मानस्य कामास्तवाः। हरिः ओम्। धन्यवादाः समर्प्यन्ते दुर्गाशरण रथ महाभागेभ्यः। इदानीं जगन्नाथ संस्कृत विश्वविद्यालय श्री विहार पुरीतः अस्माभिः साकं संलग्नः सन्ति डॉक्टर प्रमोद चंद्र मिश्र महाभागः। ये महान्तः कवयः सन्ति, आलंकारिकाः सन्ति, येषां मार्गदर्शनेन नैके छात्राः विद्यावाचस्पति उपाधिं प्राप्तवन्तः, इमे महाभागः श्रेष्ठः योगाचार्य अपि कथ्यन्ते। एतादृश महार्घरत्नान् आचार्यान् विद्वद्वरान् अहम् अनुरुन्धे सर्वेषाम् अतिथीनां सुरभारती समुपासकानां वाचिकं स्वागतं व्याहर्तुं स्वकीयेन स्वागत भाषणेन सभाम् इमां नन्दतु इति प्रार्थ्यन्ते डॉक्टर प्रमोद चंद्र मिश्र वर्याः। चतुर्मुख मुखं भोज वनहंसवधर्ममा मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। अस्माकं सर्वेषां महद्भागधेयं
यद वयम व्यासतः संचालितेस्मिन् महनीये कार्यक्रमे संयुक्ताः भवामः प्रति रविवासरम् प्रवर्तते कार्यक्रमः अद्यत् वयम् पश्यामः एकः महनीयः विषयः निश्चितोऽस्ति सः विषयः भवति नैषधीयचरितगवेषणाधारा नैषधीयचरितम् सर्वोत्तमं महाकाव्यं संस्कृतवाङ्मयस्य यद् विषये उच्यते उदिते नैषधे काव्ये कोमाघः क्वच भारवी एवं भूतं यत् काव्यं यद् विषये सूक्तिः प्रवर्तते नैषधं विद्वद् औषधं विदुषाङ् औषधस्वरूपं एव नैषधं पुनः अत्र अमृतधारा प्रवहति काव्यं नाम अमृतं नात्र सन्देहः तस्य प्रवाहार्थम् अस्माकं समन्वयकमहोदयः निरन्तरं यतन्ते वयं पश्यामः नैषधसदृशस्य विषयस्य अद्य यद्विवेचनं भविष्यति तद्विषये किं वा वदिष्यामः अत्र अमृततः अपि अधिकं स्वादु वर्तते तदर्थम् उच्यते सुरा अमृतं सुधा अत्यन्तं मनोहरं वस्तु सर्वोत्तमं वस्तु समग्रे ब्रह्माण्डे किन्तु कं पृच्छामः सुरास्वर्गे वयमेव सदा भुवि किं वा काव्यरसस्वादु किं वा स्वादीयसी सुधा सुधायाः स्वादुत्वम् अधिकम् अथवा काव्यस्य स्वादुत्वम् अधिकम् कं प्रख्यामः तस्य अमृतस्य शब्दस्य व्यवहारं वयं कुर्मः परन्तु तस्य स्वरूपं अस्माभिः न ज्ञातं किन्तु अत्यन्तं रमणीयं वस्तु इति सर्वैः स्वीकृतम् अस्ति तादृशं यत् ततः अधिकं भवति काव्यं परन्तु काव्ये दृश्यते नैषधीयचरिते यत् सुधातः अपि अधिकं स्वादु वर्तते तदर्थम् उच्यते नैषधे रसैः कथा यस्य सुधावदीरिणि एवं भूता या कथा सुधातः अपि अधिकामृतदायिनी आनन्ददायिनी तस्याः विचारधारा अग्रे आगच्छति वयं श्रोष्यामः तदर्थम् उत्कर्णः वयं कार्यक्रमस्य प्रारम्भे अस्य एव सभाविशेषस्य ये अध्यक्षवर्याः सन्ति कुलपतिमहोदयाः आचार्यः हरे कृष्ण शतपथीमहोदयाः तेषाम् आदौ वयं स्वागतं कुर्मः येषां वाक्यामृतैः तृप्ता विबुधा भुवि सर्वदा सादरं स्वागतं ते तां श्रीहरे कृष्णवाग्मिनां येषां वाक्यामृतैः तृप्ता विबुधा भुवि सर्वदा येषां वाक्यामृतं ईदृशं यत्र भुवि सर्वे तृप्ताः भवन्ति एवं जापान देश इत्यादिकं गविकविकृतम् आचार्यवर्यैः तत्रापि एङ्ग्लोभाषा विशारदानां संस्कृतभाषा चणानां विविधभाषा विशारदानां एवं भूतानां अस्माकम् अध्यक्षवर्याणां यद् वचनं तदेव वयं पश्यामः यत् येषां वाक्यमृतैः तृप्ताः विबुधा भुवि सर्वदा अत्र विबुधाः नाम देवाः विबुधाः नाम पण्डिताः ज्ञानिनः ज्ञानिनः सुप्ता भवन्ति वयं पश्यामः सर्वासु सभासु सर्वे अपेक्षन्ते आचार्य हरे कृष्णमहोदयाः सन्ति ते यदा वक्ष्यन्ति तदा एव सुधाविष्यर्भविष्यति इति अपेक्षया सर्वे तिष्ठन्ति पुनश्च येषां कण्ठतः श्रोयितं स्तोत्रं श्रुत्वा विबुधाः देवाः अपि परितृप्ताः भवन्ति येषां वाक्यामृतिः तृप्ता विबुधा भुवि सर्वदा एवम् एकमपि दिनं नास्ति यस्मिन् दिने अस्माकम् आचार्याणां वक्तव्यं नास्ति प्रत्यहं ये भासन्ते बुधान् तोषयन्ति सादरं स्वागतं तेषां श्रीहरे कृष्णवाग्मिनाम् एवं भूतानां विद्वद्वराणां कुलपतिप्रवराणां वयं स्वागतं सुस्वागतं व्याहरामः अस्माकम् अध्यक्षवर्याणां येषाम् अमृततुल्यं वचनं श्रोतुं प्रति रविवासरम् किञ्चित् अपूर्वं भागधेयम् अस्माभिः प्राप्तमस्ति पुनश्च न केवलम् एवं वयं पश्यामः
अत्र कार्यक्रमस्य विषयस्य उपस्थापनं कर्तुं समागता सन्ति सुनेली देवी महोदयाः। सुनेली देवी विदुषी साधारण जानिमंत्रिताः नैषधीयामृतं दातुं तस्या सुस्वागतं मुदा यंजा विदुषी निमंत्रिता अस्ति कस्य पक्षतः अस्माकं व्यासश्री परिवार पक्षतः या निमंत्रिता अस्ति नैषधीयामृतं दातुं तदर्थं तस्याः स्वागतं सुस्वागतं वयं व्याहरामः। सुनेली देवी विदुषी सादरं जानिमन्त्रिता नैषधीयामृतं दातुं तस्याः सुस्वागतं मुदा एवं भूते महनीय कार्यक्रमे उपस्थिता सन्ति प्रस्तावनार्थं आचार्यः हरे कृष्ण मेहर महोदयाः। एते तावत् सुकवयः सुप्रतिष्ठिताः कवयः श्री हरे कृष्ण सुधियान् मेहराणं सुमेधसाम् सादरं स्वागतं कुर्वे व्यासश्री काव्यमण्डपे एवं भूते महनीय काव्यमण्डपे वयं हरे कृष्ण मेहर महोभागानां स्वागतं कुर्मः। पुनश्च एवं भूतः कार्यक्रमः कथं भवति तत्र मूलं किम् मूलभूतः ये तेषां स्वागतं वयं व्याहरामः। काव्यामृतं पाययितुं जतन्ते ये प्रतिक्षणम् अस्मान् काव्यामृतं पाययितुं ये प्रतिक्षणं जतन्ते सानन्दं स्वागतं तेषां बुद्धस्तरसरङ्गिणां तेषां वयं स्वागतं कुर्मः येषां प्रतिक्षणं प्रयत्नः एवं भूतः कार्यक्रमः निर्विघ्नतया प्रचलतु इति। अस्माकम् अत्र संयोजिका डॉक्टर प्रीति पुजारा महाभागा विद्यते। डॉक्टर प्रीति पुजारा जा ज्योतिकात्र सभास्थले स्वागतं स्वागतं तस्या व्यासश्री ज्ञान मंडपे एवं प्रीति पुजारा महाभागा जास्ति तस्याः वयं स्वागतं कुर्मः। डॉक्टर प्रीति पुजारा जा ज्योतिकास्ति सभास्थले सादरं स्वागतं तस्या व्यासश्री ज्ञान मंडपे एतत् केवलं इतः पूर्वं हरे कृष्ण मेहर महोदयानां स्वागतं कृतम् इतः पूर्वं हरे श्री हरे कृष्ण सुधियान् मेहराणं सुमेधसाम् सादरं स्वागतं कुर्वे व्यासश्री काव्यमण्डपे एतेषां महोदयानां स्वागतं सुस्वागतं वयं व्याहरामः। न केवलम् एतत् समग्र भारतवर्षस्य विद्वांसः अत्र संयुक्ताः सन्ति तेषां सर्वेषामपि स्वागतं कर्तव्यम्। उपस्थितानां सर्वेषां सुधियां श्रीमतां सतां सस्नेहं स्वागतं कुर्वे नैषधीयविवेचने सर्वेषां संयुक्तानां विदुषां वयं सुस्वागतं व्याहरामः। जयतु भारतं जयतु संस्कृतम्। धन्यवादाः गुरुवर्यः। सुललितं सरसं काव्यमयं आह्लादकरमिदं स्वागत भाषणं चासीत्। आचार्यवर्येभ्यः प्रमोदचन्द्रमिश्रमहाभागेभ्यः कृतवेदित्वं च समर्पयामि। भूरि भूरि धन्यवादाः महाभागः। आप्लावितः वयं भवतः रसभावभूषितवैखरीभिः। धन्यवादः। साम्प्रतम् अस्माभिः साकं संयोजिताः सन्ति आचार्यः हरे कृष्ण शतपथी महाभागाः, ये तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिपदम् अलङ्कुर्वाणमासन्, ये संस्कृत सेवारताः महान्तः विद्वांसः सन्ति। संस्कृतायनं विश्वायनम् इत्यादयः बहु प्रसिद्धानि पुस्तकानि एतेषां विदुषां लेखनीभिः प्रशस्तता जाताः। व्यासश्री परिवारस्य पितामहान् अस्माकं यूनां कृते आदर्शभूतान् ऋषिकल्पान् गुरुवर्यान् विविधशास्त्रविचरणदक्षान् हरे कृष्ण शतपथी महाभागान् सविनयं सश्रद्धेयम् अनुरुन्देहम् आशीर्वाद प्रदानेन मार्गदर्शनेन च अस्मान् प्रेरयन्तु तथा स्वकीयेन उद्बोधनेन अस्माकं दिशानिर्देशं कुर्वन्तु इति।
महाभागा समवेता सन्ति या गंगाधर मेहर विश्वविद्यालय ओडिशा संबलपुर स्थान प्राध्यापिका रूपेण कार्यरता वर्तन्ते। इमे संस्कृत सेवा रता लब्ध प्रतिष्ठिता सुवर्ण चंद्रक प्राप्ता विदुष्यः अस्माकम् अद्य दिनस्य सभायां मुख्य वक्तृ रूपेण समायाताः सन्ति। एताभिः नैकानि विद्वत्पूर्णानि शोधपत्राणि लिखितानि तथा संस्कृत अनुसंधानस्य क्षेत्रे एतासां विदुषीणाम् उल्लेखनीयं योगदानं वर्तते। एतासां महाभागानां हर्षप्रकर्षेण व्यासश्री मञ्चे विशिष्ट व्याख्यान प्रदान हेतु स्वागतं भवति। डॉक्टर सुनीली देई महाभागा अनुरुध्यन्ते अधुना व्यासश्री परिवारेण समायोजिते व्याख्यान माला रूपायिते समनुष्ठीयमाणे पुण्ये यज्ञे वाणी स्वरूपम् अर्घ्यं समर्पयितुं सुनीली देई अनुरुध्यते स्वविषयं उपस्थापयितुं। विषयः वर्तते नैषधीय चरिते गवेषणा धारा। स्वागतमस्ति महोदय। धन्यवादः तिथिपुत्र महोदय। सर्वेभ्यः नमो नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। सामेव सतु जिह्वायां वीणापुस्तकधारिणी मुरारीवल्लभादेवी सर्वशुक्ला सरस्वती। मन्नाथः श्री जगन्नाथः मद्गुरुः श्री जगद्गुरुः मदात्मा स भूतात्मा तस्मै श्री गुरवे नमः। मुखं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपतमहं वन्दे परमानन्दमाधवम्। सदाशिव समारम्भम् शङ्कराचार्यमध्यमम् अस्मदाचार्यपर्जनम् वन्दे गुरु परम्परम्। अन्तर्जालेन संयुक्तेभ्यः सर्वेभ्यः नमो नमः। प्रथमं तावत् प्रणामं विनिवेदयामि महर्षि व्यासदेव राष्ट्रिय प्राच्य विद्या गवेषणा केन्द्रस्य सभापतिभ्यः व्यासश्री परिवारस्य अध्यक्षत्वेन मार्गदर्शकेभ्यः तिरुपतिस्थ केन्द्रीय संस्कृतस्य तथा किस् विश्वविद्यालयस्य लब्धावसर कुलपतिपादेभ्यः मम गुरुपादेभ्यः प्रोफेसर हरेकृष्ण शतपथी महाभागेभ्यः देशम् गुरुपादानाम् आशीर्वादं विना मादृशीनां शिष्याणाम् अभ्युदयः न सम्भविष्यति। प्रणमामि प्रातः वन्दनीयान् स्वागतिका आचार्यान् व्यासश्री परिवारस्य प्राणसदृशान् श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य लब्धावसर प्राप्तान् आचार्यान् प्रोफेसर प्रमोद चन्द्र मिश्र महोदयान् सभक्तिकं प्रणामं जीवनव्यापिनी संस्कृत सेवायां उत्सर्गीकृत प्राणेभ्यः मम शुभचिन्तकेभ्यः सन्मार्गदर्शकेभ्यः लब्ध प्रतिष्ठित कविप्रवरेभ्यः गंगाधर मेहर स्वयं शासित महाविद्यालयस्य स्नातकोत्तर संस्कृत विभागस्य लब्धावसर वरिष्ठ उपाचार्येभ्यः विभागीयः डॉक्टर हरेकृष्ण मेहर महोदयेभ्यः देशम उपस्थित्या अहम् नितरम् आनन्दिता अस्मि। यथोचितं सम्मानं नमस्कारं च ज्ञापयामि अद्यतन शतक व्याख्यानान्तर्गते शतक काव्य व्याख्यानान्तर्गते नैषधीय चरिते गवेषणा धारा इति चर्चा सत्रस्य संयोजिकाभ्यः गुजरात प्रदेशस्य अहमदाबाद नगरस्य संस्कृत अध्यापिकाभ्यः विशिष्ट कवयित्रीभ्यः जस्याम् परिचयः मम व्यासश्री पक्षतः अन्तर्जाले आयोजिते कवि सम्मेलने संजातः। जस्याम् श्रुति मधुर कविता श्रवणेन अहम् नितराम् आह्लादिता जाता। सादरं प्रणति पुरासरं असकृत
कृतज्ञतां च ज्ञापयामि मम प्रेरणादायिभ्यः पूज्य पादेभ्यः महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा केन्द्रस्य प्रतिष्ठातृभ्यः अद्यतन व्याख्यानस्य समन्वयकेभ्यः श्री सीताराम वैदिक आदर्श संस्कृत महाविद्यालयेभ्यः आचार्येभ्य महाविद्यालयस्य आचार्येभ्य डॉक्टर बुद्धेश्वर षडंगी महावाग्येभ्यः जे महोदयाः अनेन शतशत संस्कृत ग्रंथ व्याख्यान माध्यमेन मम तथा सर्वेषां संस्कृत शुद्ध छात्राणां संस्कृत शुद्ध कार्य मार्गम सरली कुर्वन्ती नवीन दिशं च प्रदर्शयन्ती पुनः पुनः कार्तज्ञं ज्ञापयामि बुद्धेश्वर षडंगी महोदयेभ्यः जे महोदया मयि स्थितां संभावनां अवेक्ष्य नैषधीय चरित्रे गवेषणा धारा विषये वक्तुं सुजकं प्रदत्तवन्तः सुष्ठु उच्यते भाषेन कर्तारः सुलभा लोके विज्ञातारस्तु दुर्लभः कायदेशन अपि दुष्यन्त मुख्येन उक्तं किंबा अभविष्यत् अरुणस्तमस्यां विभेता तं चेत् सहस्र किरण धुरी न करिष्यत् अतः एतदर्थं पुनः धन्यवादं ज्ञापयामि बुद्धेश्वर षडंगी महाभागेभ्यः अत्र अन्तर्जालीय संयुक्तेभ्यः सर्वेभ्यः मम गुरुभ्यः सत्यनारायण आचार्य वरेभ्यः डॉक्टर प्रशांत कुमार महाला महाभागेभ्यः ज्येष्ठ कनिष्ठेभ्यः गुरु छात्रेभ्यः संस्कृत अनुरागेभ्यः यथोचितं प्रणामं नमस्कारं स्नेह श्रद्धादिकं प्रदाय साक्षात् नैषधीय चरिते गवेषणा धारा इति विषयस्य व्याख्यानं प्रति गच्छामि प्रथमं तावत् अहं कथयामि संस्कृत काव्यानां उपरि शोधकार्य करणेन समाजस्य व्यक्तिविशेषस्य च को लाभः भविष्यति शरीरस्य पुष्टिसाधनार्थं यथा वयं खाद्यं खादामः तथैव मनसः पुष्टिसाधनार्थं वयं साधु काव्यं पठामः सुस्यामश्च काव्यं भवति मनसः रसायनम् मनसि सुस्थे शरीरमपि सुस्थं भविष्यति सुस्थ शरीर मनोयुक्तः मनुष्यः धर्मार्थ काममोक्ष लाभे समर्थः भवति साहित्य दर्पणे उच्यते चतुर्वर्ग फलप्राप्तिः सुखात् अल्प धियामपि काव्यातेव जतस्तेन तत्स्वरूपं निरूप्यते अपि च धर्मार्थ काममोक्षेषु वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधु काव्य निसेवनम् काव्य प्रकाशे अपि कथ्यते काव्यं यशसे अर्थकृते व्यवहार विदे शिवेतर क्षतये सद्यः परनिवृत्तये कांता समीतत्वयो उपदेश युजे उपयुक्तेभ्यः श्लोकेभ्यः ज्ञायते यत् काव्य माध्यमेन चतुर्वर्ग फलप्राप्ति चतुष्षष्ठी कलासु दक्षता मनोरंजनम जस लाभ अर्थलाभ व्यवहारे कुशलता रसास्वादन पूर्वक सद्य सुख प्राप्ति कांता समेत उपदेश लाभश्च भवन्ति संप्रति अहम कथयामि नैषधीय चरित महाकाव्यस्य उपरि वयम् शोधकार्यं किमर्थं करिष्यामः नैषधीय चरिते समाज हितकारकाणि मानव कल्याणकारिणी कानि कानि उपादानानि सन्ति जस्मात् कारणात् वयम् तस्य काव्यस्य उपरि शोधकार्यं कर्तुं प्रवृत्ताः भविष्यामः अस्य समाधानं कविना महाकविना श्रीहर्षेण स्वयमेव प्रारंभिक श्लोके कृतम् तथा हि निपीय जस्य हिति रक्षिणः कथम् तथा आद्रियन्ते न बुधाः सुधामपि नळः शीतच्छत्रितकीर्ति मण्डलः सराशि राशिन् महसा महजलः वास्तवतः धन्य धन्य महाकविः श्रीहर्ष येन नळस्य निष्कळङ्क चरित्रमेव येन नळस्य आगच्छन्तु त्रहि ज्ञानश्याम नैषधीय चरितस्य रचयितुः श्रीहर्षस्य
तथा नैषधीय चरित महाकाव्यस्य किं तावत् वैशिष्ट्यम्। सिंहस्य कृतम् नैषधीय चरित महाकाव्यम् भट्टीकृतम् रावणवध महाकाव्यम् च इति महाकाव्यद्वयम् युगपत् पंच महाकाव्येषु पंचम स्थानम् अधिकरति। गृहत्रये काव्य मध्ये अपि नैषधीय चरित महाकाव्यस्य परिगणना क्रियते। भारवीकृतम् किरातार्जुनीय महाकाव्यम्, माघकृतम् शिशुपालवध महाकाव्यम्, सिंहस्यकृतम् नैषधीय चरित महाकाव्यम् चेति त्रितयम् बृहत्त्रयी रूपेण प्रख्यातम् अस्ति। नैषधीयस्य चरितम् नैषधीय चरितम् महत्काव्यम् महाकाव्यम्, नैषधीय चरितम् अधिकृत्य कृतम् महाकाव्यम् नैषधीय चरित महाकाव्यम्। नैषधीयस्य इत्युक्ते निषेध देशस्य राज्ञः नलस्य इति बुध्यते। चरितम् नाम चरित्रम्। निषेध शब्दात् तस्य इदम् इति सूत्रेण निषेधा नाम अयम् इति निषेध सम्बन्धिनी वा इत्यर्थे अण् प्रत्यय भूता नल्षध शब्दस्य व्युत्पत्ति भवति। नल्षध नाम निषेध देशस्य राजा नलः। नल्षधम् नलम् अधिकृत्य कृतम् काव्यम् नैषध काव्यम् वा महच काव्यम् महाकाव्यम् नैषध महाकाव्यम् इति ज्ञायते। विकल्पेन नैषधीय चरित महाकाव्यम् अपि वक्तुम् शक्यते। ततः नैषध शब्दः वृद्धसंज्ञक भवति। नैषध शब्द वृद्धसंज्ञकत्वात् वृद्धा छः इति प्रत्ययेन इति सूत्रेण छ प्रत्यय भवति। ततः परम् आय नै नेह फडख छघम् प्रत्ययादीनाम् इति सूत्रेण छकार स्थाने इयकार आदेश भवति। नैषध इयम् नैषध इय इति स्थिते जस्यति च इति सूत्रेण नैषध शब्दस्य अन्त्य अकार लोपे सति नैषधीय पदस्य निष्पत्ति भवति। नैषधीयस्य निषध देशस्य राज्ञः नलस्य चरितम् जस्मिन् महाकाव्ये वर्णितम् अस्ति तत् महाकाव्यम् भवति नैषधीय चरित महाकाव्यम्। नैषधीय चरित महाकाव्यस्य रचयिता भवति महाकवि श्रीहर्षः। भगवत्याः सरस्वत्याः विग्रहधारी विश्वविश्रुतः वैदेश्य वैभव विज्ञवर श्रीहर्ष संस्कृत साहित्याकाशे कायिदास भारवी माघ इव एकः सुप्रसिद्ध कविः भवति। तस्य अनुपम काव्यकला उच्चकोटेः विद्वता नैसर्गिकी कविविदग्धता च सहोदय पाठकान् आकर्षयति। लोकतर प्रतिभा समन्वितस्य श्रीहर्षस्य सदृशः नान्य कोऽपि कोविद कविः संस्कृत साहित्याकाशस्य दृष्टिपथम् आरोहति। कविः श्रीहर्ष क्रमेण एकः दार्शनिक पण्डितः कविश्च। श्रीहर्षस्य पितुः नाम श्रीहिरा मातुः नाम च मामलादेवी। महाकवि श्रीहर्ष कान्यकुब्जाधीश्वरस्य तस्य पुत्रस्य च सम्मानितः राजकविः आसीत्। स्वकीये नैषधीय चरिते सः उल्लिखति यत् ताम्बूलद्वयम् आसनं च लभते जः कान्यकुब्जेश्वरात्। अतः अस्य समयः द्वादशशताब्द्याः उत्तरार्ध इति स्वीक्रियते। महाकवि श्रीहर्षेण नैषधीय चरितम् तज्ज्य विचार प्रकरणम् नवसाह शङ्क चम्पु विजय प्रशस्ति गौडवंशी कुल प्रशस्ति अर्णव वर्णन शिवशक्ति सिद्धि खण्डन खण्ड खाद्य प्रभृतय ग्रन्थः रचितः। नैषधीय चरित महाकाव्यस्य वैशिष्ट्यम्। महाकविना श्रीहर्षेण प्रणीतम् नैषधीय चरितम् नाम महाकाव्यम् पंच महाकाव्येषु अन्यतमः भवति। श्रीहर्षस्य अद्वितीय निदर्शनं भवति एतत् महाकाव्यम्। अपि तु विविध विषयाणां विश्वकोश इव इदं महाकाव्यं
विभाति वेद वेदांगानां निखिलानां दर्शनानां पुराणानां मंत्रतंत्राणां सामुद्रिक शास्त्र शिल्पकलादीनां इत्यादीनां सर्वेषां शास्त्राणां अपाम रत्नाकरः एव इदं महाकाव्यं विराजते। द्वाविंशति सर्ग विशिष्टे अस्मिन् महाकाव्ये निषद देशस्य राज्ञः नलस्य विदर्भ राजकन्यायाः दमयन्त्याः प्रणय गाथा तथा तयोः विवाह कथा सरसतया विशदतया च वर्णिता अस्ति। संस्कृत साहित्ये अन्येषां कवीनां सदृशः श्रीहर्षेण स्वकीय महाकाव्यस्य कथावस्तु महाभारतस्य वर्णपर्वस्तात् नल दमयन्त्याः प्रसिद्ध पौराणिक काव्याख्यानात् प्रसिद्ध पौराणिक आख्यानात् गृहीत अपि क्षुद्र आख्यानम् इदं स्वकीय उत्कर्ष काव्यशैली माध्यमेन महाकलेवर युक्तं महाकाव्य समन्वितं द्वाविंशति सर्ग विशिष्टं च तेन कृतम्। संस्कृत साहित्य आकाशे महाकवि श्रीहर्ष लालितपूर्ण पद प्रयोगे प्रसिद्धिं प्राप्नोति तथा च उच्यते उपमा कालिदासस्य भारवे रथगौरवं नैषधे पदलालित्यं माघे सन्ति त्रयगुणाः। नैषधे पदे पदे लालित्यपूर्ण पदस्य प्रयोगः दृश्यते। देशां पदलालित्यस्य अनुपता कल्पना चमत्कृति सहोदयानां रसिकानां चेतांसि रंजयन्ति। क्वचित् प्रसादः क्वचित् माधुर्यं क्वचित् ओजगुणश्च लक्ष्यन्ते अस्मिन् काव्ये। प्रसाद माधुर्य गुणाभ्यां सह पदलालित्यं विचित्रम् आभं तनोति अत्र। दमयन्त्याः सौन्दर्य गुण प्रकाशस्थले कविना उक्तं धन्यासि वैदर्भी गुणै रुदारे जया समाकृष्यत नैषधो अपि इतः स्तुतिः का खलुचन्द्रिकाया जत अवधिम अपि उतरली करोति। श्रीहर्षस्य नैषधीय चरितं महाकाव्यं श्रीहर्षस्य असाधारण पांडित्यं अलौकिक प्रतिभां अनुपम पदलालित्यं च प्रकाशयति। पांडित्येन परिपूर्णम् इदं काव्यं विदुषां कृते औषधि स्वरूपम् अस्ति। यतो हि इदं महाकाव्यं औषध सदृशं विदुषां अज्ञान रोगाणां दूरीकरणं करोति। विद्वांसः एतत् महाकाव्यं पठित्वा तेषां ज्ञान विज्ञानानां विद्यानां च कौशलस्य विकासं कुर्वन्ति स्म। संक्षेपेण नैषधीय चरितं विद्वत् परेभ्यः ज्ञानस्य क्रीडनकम् आसीत्। तस्मात् उच्यते नैषधं विद्वत् औषधं। महाकवि श्रीहर्ष अतीव भावुकः सरसः सहोदय कविश्च आसीत्। अतः तस्मिन् महाकाव्ये प्रकृतेः मनोरम सुषमा विद्यते। काव्यशिल्पे आह्लादक रुचिर छन्दयोजना अत्यधिक गुरुत्वपूर्ण आसीत्। रसानन्दस्य अनुभूति काव्यस्य हृदयगमात् अनन्तरम् एव प्राप्यते। परन्तु ललित छन्दयोजना सर्वदैव आनन्दम् अनुभूयते। महाकवि श्रीहर्ष नैषधीय चरिते रसम तथा वर्ण विषयक अनुरूप सुश्लिष्ट छन्दयोजना सम्यक्तया करोति। वंशस्थ छन्दसा चत्वारः सर्गाः अनुष्टुप् छन्दसा वसन्तत्रयक छन्दसा च द्वे सर्गे उपनिबद्धा। एतद् भिन्नं पृथ्वी मालिनी शिखरिणी आदि छन्दाः छन्दसः छन्दसां प्रयोग श्रीहर्षेण तेषु तस्य काव्ये क्रियते। महाकविना श्रीहर्षेण नैषधीय चरिते अलङ्कारस्य बहुल प्रयोग क्रियते। महाकाव्ये अस्मिन् शब्दालङ्कारस्य अर्थालङ्कारस्य शब्दालङ्कारस्य अलङ्कारस्य च प्रयोगं कृत्वा अर्थसौन्दर्यस्य अभिवृद्धिं साधयति। शब्द अलङ्कारेण सह अर्थकविना क्रियते।
शब्दालंकारेषु अनुप्रास श्लेषादय अलंकारः पुनः तस्य अति प्रियः भवन्ति। श्लिष्ट श्लिष्ट पद संयोजनायां यः अप्रतिद्वंद्वी आसीत् शब्दालंकार इव अर्थालंकाराणां प्रयोगेषु अपि सः सिद्धहस्तः आसीत्। तस्य काव्ये उत्प्रेक्षा समासोक्ति अर्थान्तरन्यासादि अर्थालंकाराणां चमत्कारिता लक्ष्यते। श्रीहर्षस्य दार्शनिक ज्ञानम् अतीव प्रौढः उच्चकोटिरं च आसीत्। विविध विद्या पारदर्शी श्रीहर्ष अद्वैत वेदान्तस्य प्रौढाचार्यः आसीत्। सः श्लिष्ट प्रयोगात् अतिरिक्तं व्याकरणं न्याय वैशेषिक सांख्य योग वेदांत मीमांसा चार्वाक बौद्ध जैन जैनादि दर्शनानां दुरुहान सिद्धांतान यत्र तत्र काव्येषु वर्णयति। महाकवेः श्रीहर्षस्य नैषधीय चरिते व्यंग्य वर्णना अत्यधिक परिमाणेन परिदृश्यते। परिहासपूर्ण वर्णना राजकुमारी दमयन्त्याः स्वयंवर काले परिलक्ष्यते। नैषधीय चरितस्य मुख्य रसः भवति श्रृंगार रसः। अत्र प्राधान्येन श्रृंगार रसस्य वर्णना भूत्यपि गुणतया अन्येषां रसानां वर्णनम् अपि समुपलभ्यते। श्रृंगार रसे अपि विप्रलम्ब श्रृंगार संभोग श्रृंगार चेति परिलक्ष्यते। संस्कृत साहित्ये महाकविना भारविना जा विविध चमत्कार चमत्कृता कला प्रधाना नाना अलंकारे ही अलंकृता शैली प्रकटिता तस्य विकासः माघेन कृतः। तस्य चरम उत्कर्ष साधनम् श्रीहर्षेण संपादितम्। संस्कृत साहित्य आकाशे कवेः माघस्य आविर्भावात् पूर्वं भारवेः किरातार्जुनीयस्य महाकाव्यस्य प्रसिद्धि आसीत्। परन्तु यदा महाकाव्यस्य उद्भव अभवत् तदा भारवेः किरातार्जुनीय महाकाव्यस्य गौरवं लुप्तम् अभवत्। यदा श्रीहर्षस्य नैषधीय चरितम् नाम महाकाव्यस्य आविर्भाव अभवत् तदा किरातार्जुनीयं शिशुबाल वध महाकाव्यः गौरवं अस्तमितं जातम्। अतः उच्यते तावत् भा भारवे भाति जावत् माघस्य नदयः उदिते नैषधीय काव्ये क्व माघः क्व च भारवेः। वास्तवतः श्रीहर्षस्य नैषधीय चरितम् रस गुण रीति अलंकार छंद लालित्यपूर्ण पद विन्यास आदि संयोजने पांडित्य प्रतिभा वर्णनादिषु क्षेत्रेषु च किरातार्जुनीय शिशुपालवध महाकाव्ये अतिरिच्यते। संप्रति शिशुपालवध आधारीकृत्य गवेषणा केन प्रकारेण शोध छात्रैः क्रियते तस्मिन् विषये अहम् वक्तुं गच्छामि। अद्यावधि नैषधीय चरित महाकाव्ये अद्यावधि नैषधीय चरित महाकाव्यस्य उपरि जानि जानि मम हस्तगतानि शोधकार्याणि संपादितानि तानि शोधकार्याणि अहम् क्रमेण कथयामि। प्रथमतः नैषधीय चरित महाकाव्यस्य उपरि बहुनि शोधकार्याणि संपादितानि सन्ति। प्रथमतः नैषध काव्य का सौंदर्य शास्त्रीय अध्ययन हिंदी भाषया क्रियते। अत्र आग्रातः प्रियंका चौधरी एषा शोधछात्रा चतुर्दशोत्तर द्विसहस्रतमे अयम शोध प्रबंध संपादितः। पुनः नैषध चरित दर्शन भावना अयम शोध प्रबंध अपि आंग्ल भाषया। अत्र अस्य शोध प्रबंध से रचयिता भवति मधुमिता चटर्जी व बर्दा विश्वविद्यालयतः द्वादशोत्तर द्विसहस्रतमे अयम शोध संदर्भ संपादितः। तदनन्तरं नैषधीय चरित्मे अर्थालंकार विधान का विश्लेषणात्मक अध्ययनम् एतत् अयम शोध प्रबंध पंचम पंजाब विश्वविद्यालयतः शोध छात्रेण रामनिवास शर्मा महोदयेन त्रयोदशोत्तर द्विसहस्रतमे संपादितः।
नैषद महाकाव्य की सूक्तियों का विवेचनात्मक अनुशीलन अयम शोध प्रबंध अपि हिंदी भाषाया अस्ति। अयम शोध प्रबंध अवधेश प्रताप सिंह विश्वविद्यालयतः शोध छात्रेण कांचन जिज्ञासी महोदयया संपादितः 2-2000 ख्रीष्टाब्दे। पुनः नौषद महाकाव्ये अलंकाराणां पर्यालोचनम् अयम शोध प्रबंध संस्कृत भाषाया अस्ति। अयम शोध प्रबंध वाराणसीस्थ संपूर्णानंद संस्कृत विश्वविद्यालयस्थ शोध छात्रेण रुद्रनाथ तिवारी महोदयेन 2-2000 ख्रीष्टाब्दे शोध प्रबंध कृतः। पुनः नैषद महाकाव्ये तद्धितान्त प्रयोगाणां समीक्षणम् अयम शोध प्रबंध अपि संस्कृत भाषया एव अस्ति। अयम शोध प्रबंध तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठतः शोध छात्रेण तिरुमल्ला महोदयेन कृतः। पुनः नैषद महाकाव्ये समागतानां विशिष्ट प्रयोगाणां व्याकरण दृष्ट्या परिशीलनम् अयम शोध प्रबंध वाराणसीस्थ संपूर्णानंद संस्कृत विश्वविद्यालयतः शोध छात्रेण सुशील कुमार त्रिपाठी महोदयेन संपन्न कृतः। नैषधीय चरित में प्रयुक्त आख्यान अयम शोध प्रबंध अयम शोध प्रबंध हिमाचल प्रदेशतः हिमाचल प्रदेश विश्वविद्यालयतः जीवन भारद्वाज इति शोध छात्रेण 2-2000 कृतः। पुनः नैषधीय चरित महाकाव्यस्थ कृदंत पदानां समीक्षात्मक अध्ययनम् अयम शोध प्रबंध वाराणसीस्थ काशी हिंदू विश्वविद्यालयतः ओंकारेश्वर उपाध्याय शोध छात्रेण 2-2000 ख्रीष्टाब्दे कृतः। पुनः नैषधीय चरित महाकाव्ये ध्वनि विमर्श अयम शोध प्रबंध संस्कृत भाषाया अस्ति। अयम शोध प्रबंध शोध छात्रेण गौरीकांत झा अनेन शोध छात्रेण दिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय विद्यापीठतः अयम शोध प्रबंध कृतः। पुनः नैषधीय चरित में प्रयुक्त श्लेषालंकार अयम शोध प्रबंध हिंदी भाषाया अस्ति। अयम शोध प्रबंध दुजेंदर वल्लभ शर्मा अनेन शोध छात्रेण दिल्ली विश्वविद्यालयतः 2-2000 ख्रीष्टाब्दे शोध प्रबंध संपन्न कृतः। नैषधीय चरितस्य पर्यावरण दृष्ट्या पर्यालोचनम् अयम शोध प्रबंध संस्कृत भाषाया अस्ति। अयम शोध प्रबंध वाराणसीस्थ संपूर्णानंद संस्कृत विश्वविद्यालयतः शोध छात्रेण रजनीश तिवारी महोदयेन संपन्न कृतः। नैषधीय चरिते काव्य तत्व विमर्श अयम शोध प्रबंध संस्कृत भाषाया एव लिखित अस्ति। अनेन अयम शोध प्रबंध गणेश राज जोशी इति शोध छात्रेण वाराणसीस्थ काशी हिंदू विश्वविद्यालयतः 2-2000 नैषधीय चरिते नायिका चरित विमर्श अयम शोध प्रबंध शोध छात्रेण सुमन श्रीवास्तव महोदयेन संपन्न कृतः। वाराणसी
संपूर्णानंद संस्कृत विश्वविद्यालय सप्तोत्तर द्विसहस्रतमे ख्रीष्टाब्दे पुनः नैषधीय महाकाव्ये मनोवैज्ञानिकं विश्लेषणम् अयम् शोध प्रबंधः अजय कुमार नंद शोध छात्रेण संपन्नं कृत्वा तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठतः पुनः नैषध काव्य का सौंदर्य शास्त्रीय अध्ययन अयम शोध प्रबंध प्रियंका चौधरी महोदय संपन्न कृत आग्रात अस्ति अस्ति दृष्ट्या कथयामि नैषधीय चरित महाकाव्यस्य उपरि बहुनि शोध कार्यानि सम्पन्नानि भवन्ति अपि च अन्येपि अहं बहुनि शोध निबन्ध शोध निबन्धः मया संग्रहं कृता संग्रह संगृहीता कृपया एकनिमिषम् पुनः संस्कृत विश्वविद्यालयेषु स्नातकोत्तर छात्राणां पर्यावरण प्रदूषण प्रदूषण जागर्जयः अध्ययनम् एतस्मिन् विषये अपि महाकाव्यानाम् उपरि सर्वेषां महाकाव्यानाम् उपरि अपि शोधच्छात्रः लिखितः अस्ति नैषध महाकाव्यानाम् उपरि प्राची ज्योति मध्ये सप्तदश उत्तर द्विसहस्र तमे अब्दे नैषद चरित अर्थ विचार इति शोध इति शोध पत्रम अपि तत्र प्रकाशितम अस्ति पुनः संस्कृत महाकाव्येषु यत् शोध प्रबंध अस्ति तस्मिन् मध्ये यतो हि नैषधीय चरित महाकाव्यम् एकं महाकाव्यम् अस्ति अतः तेषाम् अपि सामूहिक भावेन शोध कार्यं सम्पन्नं भवति पुनश्च बृहत्त्रयी मध्ये अपि नैषधीय चरित महाकाव्यम् आगच्छति अत्र बृहत्त्रयी मे निहितं वैदिक तत्त्व एकम समीक्षात्मक अध्ययनम तेणु बृहत्त्रयी मे निहित वैदिक तत्व एक समीक्षात्मक अध्ययन एतत् हिंदी भाषया अस्ति अयम शोध प्रबंध वीर बिहारी पांडे महोदय न कृतम अयम शोध प्रबंध वनस्थली विद्यापीठतः तेन शोधच्छात्रेण चतुरधिक द्विसहस्रतमे अब्दे सम्पन्नं कृतम् पुनश्च बृहत्त्रयी मे पर्यावरण तत्त्व एक समीक्षात्मक अध्ययनम् एतत् शोध सन्दर्भ राजेश महोदय राजेश श्रीवास्तव महोदयेन दिल्ली विश्वविद्यालयतः षडोत्तर द्विसहस्रतमे अब्दे सम्पन्नं कृतः पुनः बृहत्त्रयी मे भक्तिः इति शोध प्रबंधः हिंदी भाषया अस्ति अयम शोध प्रबंधः मीनू कौशल महोदयेन कृतः अयम शोध प्रबंधः पंजाब विश्वविद्यालयतः चतुरधिक द्विसहस्रतमे अब्दे सम्पन्नं जातम्
पुनः बृहत्त्रयी मे राजविद्या एक समीक्षात्मक अध्ययनम एति शोध प्रबंध दशरथ नामना शोध छात्रेण पंजाब विश्वविद्यालय तह दशोत्तर द्विसहस्र तमे अब्दे संपन्न कृतः। पुनः बृहत्त्रयी मे राजविद्या एक समीक्षात्मक अध्ययनम अयम शोध प्रबंध एतत् उक्तम् तस्याम् पुनश्च प्रमुख संस्कृत महाकाव्येषु शोध प्रबंध अपि समाहित प्रमुख संस्कृत नाट्यकृतियों में पूर्वरंग विधान प्रमुख संस्कृत महाकाव्यगत वैदिक आख्यान एक अध्ययन हिंदी भाषा अस्ति प्रमुख संस्कृत महाकाव्य मध्य नैषधीय चरितम अपि आगच्छति अतः तेन अपि एतत् संतोष देवी अनेन अयम शुद्ध प्रबंध संपन्न कृत कुरुक्षेत्र विश्वविद्यालयतः। पुनः प्रमुख संस्कृत रूपकंका एतत् न भवति। पुनः अस्तु सुनली महोदय हाँ हाँ अस्तु कन्क्लूजन करोतु। अहम् एतत् वक्तुं गच्छामि यत् नैषधीय चरितस्य उपरि यद्यपि बहूनि शोधछात्राणि सम्पन्नानि सन्ति तथापि नैषधीय चरितस्य उपरि अन्यापि अन्येपि बहूनि शोधकार्याणि अपेक्षितानि सन्ति यतः नैषधीय चरितं नळराज्ञः कृते उद्दिष्टम् अस्ति एकस्य आदर्श शासकस्य का भूमिका वर्तते यदि नळस्य चरित्र चित्रण माध्यमेन अपि कर्तुं शक्यते। नैषधीय चरितस्य उपरि बहूनि शोधकार्याणि सम्पन्नानि सन्ति अस्य शोध प्रबन्ध अस्य महाकाव्यस्य अनुशीलनेन बहूनि उपादानानि नूनम रूपेण संगृहीतानि भवेयु यथा नैषधीय चरित महाकाव्यस्य उपरि अपि समीक्षा समालोचनात्मकं समीक्षात्मकं अध्ययनं जातम् परन्तु नैषधीय चरितस्य महाकाव्यस्य प्रत्येक सर्गस्य उपरि अपि शोधकार्यं कर्तुं पारयिष्यन्ति शोधछात्राः यतो हि नैषधीय चरित महाकाव्यस्य प्रत्येक श्लोक ज्ञानवर्धक तथ्य भित्तिक अस्ति तेषां प्रत्येक सर्गस्य पुंखानुपुंख आलोचनेन अपि नैषधीय चरित महाकाव्यस्य अत्यधिकम उन्नति भविष्यति। पुनः समाज तेन शोध कार्येण उत्फुल्लिताः उपकृताः भी भविष्यन्ति। नैषधीय चरित द्वाविंशति सर्गेषु प्रत्येक सर्गे जे जे श्लोका सन्ति तथा प्रथम सर्गे पंच चतुः पञ्चाशत् पंच चत्वारिंशदधिक एकशततम श्लोका अस्य सर्गस्य उपरि अपि शोधकार्यं कर्तुं पारये। द्वितीय सर्गे दशोत्तर एकशत श्लोका सन्ति तृतीय सर्गे षट्त्रिंशत् अधिक एकशत श्लोका सन्ति चतुर्थ सर्गे चतुर्विंशति अधिक एकशततम श्लोका सन्ति पंचम सर्गे अष्टत्रिंशत् अधिक एकशत श्लोका सन्ति षष्ठ सर्गे त्रयोदशोत्तर एकशत श्लोका सन्ति सप्तम सर्गे नवाधिक एकशत श्लोका सन्ति अष्टम सर्गे नवाधिक एकशत श्लोका अपि सन्ति दशम सर्गे अष्टत्रिंशत् अधिकम् एकशत श्लोका सन्ति एकादश सर्गे त्रिंशत् अधिक एकशत श्लोका सन्ति द्वादश सर्गे त्रयोदशोत्तर एकशत श्लोका सन्ति चतुर्दश सर्गे एकोत्तर एकशत श्लोका सन्ति पञ्चदश सर्गे एकनवत्यधिक एकनवति श्लोका सन्ति पुनः षोडश सर्गे
त्रिंशत अधिक एकशत श्लोका सन्ति सप्तदश स्वर्गे एकविंशत्यधिक द्विशत संख्यका श्लोका सन्ति अष्टादश स्वर्गे चतुःपञ्चाशत् अधिक एकशत श्लोका सन्ति नवदश स्वर्गे सप्तषष्टि श्लोका सन्ति विंशति स्वर्गे द्विषष्टि अधिक एकशत श्लोका सन्ति एकविंशति स्वर्गे त्रिषष्टि अधिक एकशत श्लोका सन्ति द्वाविंशति स्वर्गे एकपञ्चाशत् अधिक एकशत संख्यका श्लोका सन्ति अतः अस्य नैषधीय चरित महाकाव्यस्य प्रत्येक सर्गस्य उपरि शोधकार्यं कर्तुं पारयिष्यति पुनः नैषधीय चरितस्य अध्ययनं राजनैतिक दृष्ट्या सामाजिक दृष्ट्या भाषा वैज्ञानिक दृष्ट्या भाषा विज्ञान दृष्ट्या मनोवैज्ञानिक दृष्ट्या भाषिक दृष्ट्या मानविक मूल्यबोध दृष्ट्या सकलेषु सकल दृष्ट्या नैषधीय चरित महाकाव्यस्य अध्ययनं कर्तुं पारयेत् विशेषतः नैषधीयस्य राज्ञ नळस्य चरितं यदि राज्ञ नळस्य उपरि तो मन्ये बहूनां शोध बहवः शोध छात्र प्रबन्ध स्युः परन्तु अस्य उपरि यदि शोध एक नायक एक शासक कथम भवे यदि तस्य प्रचार प्रसार क्रियते तहि समाजस्य कृते एतत् नैषधीय महाकाव्यम् अति उपकार साधकं भवेत् अहम् अन्ते एतत् वक्तुम् इच्छामि यत् योग्य शोधकर्तुः कृते शोधकार्याणाम् अभावः नास्ति यदि शोधकर्ता सम्यक् रूपेण सच्चोट भावेन एकनिष्ठ भावेन यदि शोधकार्यं करिष्यति तहि नैषधीय चरित महाकाव्ये बहूनि उपादानानि सन्ति येषाम् उन्मोचनं केवलं नैषधीय चरित महाकाव्यं न संस्कृत शास्त्रेषु जानि जानि उपादानानि सन्ति तानि तानि उपादानानि समाजस्य कल्याणे नूनं विनियुक्तानि भविष्यन्ति आउ सत व्याख्यानमाला न तो व्यासश्री परिवारेण केवलं समाहित आयोजित भविष्यति अहं तु कथयामि सहस्र व्याख्यानमाला अपि यदि भविष्यति तथापि संस्कृत साहित्ये जानि जानि रत्नानि सन्ति तानि अपि पर्याप्तानि न भविष्यन्ति अतः इति उक्त्वा अहं विरमामि बहूनि संग्रहं कृतानि परन्तु लिखित्वा न स्थापितानि तर्हि क्षम्यतां सादरं नमो नमः सर्वेभ्यः नमो नमः धन्यवादः भूरि भूरि धन्यवादः महाभागः काव्यं भवति मनसः रसायनम् इति वाक्येन आरभ्य काव्यमार्गेण कथं चतुर्वर्गफलं प्राप्तव्यम् इति वर्णितवती सुनेली महाभागा भूरि भूरि धन्यवादः आप्लावितः वयं भवतीनां व्याख्यानेन उदिते नैषधे काव्ये क्वमागः क्वच भारवी इति वाक्यम् अनुसृत्य नूनं नैषधीयचरितं महाकाव्यस्य समग्रभूतं सारभूतं तत्त्वं समुद्घाटितं भवतीभिः अद्य नितान्तं गवेषणापूर्णम् अभिनवञ्च व्याख्यानं प्रदत्तं भवतीभिः श्रीहर्षस्य वर्णनकला प्रकृतिवर्णनं छन्दोविधानं रसयोजना अलङ्कारयोजना इत्यादीनां समग्रकृतिलक्ष्यम् अभ्यासं नूनम् आह्लादकारं तथा नित्यनवीनं प्रतिभासते स्म भवतीनां व्याख्याने नैषधीयचरिते महाकाव्यगवेषणायाः नवीनः आयामः अपि उद्घाटितः अद्यदिनस्य व्याख्यानेन पुनः पौन्येन धन्यवादम् अधुना व्यासश्रीपरिवारस्य पितामहान् अस्माकं यूनां कृते आदर्शभूतान् ऋषिकल्पान् गुरुवर्यान् विविधशास्त्रविचरणदक्षान् हरे कृष्ण शतपथि महाभागान् सविनयम् अनुरुन्धेऽहम् आशीर्वादप्रदानेन मार्गदर्शनेन च अस्माकम् अस्मान् प्रेरयन्तु इति गुरुवर्यान् धन्यवादाः प्रीतिपुजारामहोदयाः सर्वेभ्यः नमो नमः अद्य अस्माकं सौभाग्यः नैषधीयचरिते
गवेषणाधारा इति विषयम् अधिकृत्य विशिष्ट विदुषां प्रोफेसर हरेकृष्ण मेहर महोदयानां भाषणं संजातं तदेव तत्त्वमूलकम् आसीत्। वयं सर्वे उपकृताः। अत्र व्यासश्री परिवारस्य ये सदस्याः उपस्थिताः, ज्येष्ठाः, वरिष्ठाः, प्रवीणाः, तरुणाः, सर्वे एव उपकृताः। सुनेलिदेई महोदयायाः यदुपस्थापनं तत् तथ्यमूलकं, तेन भाषणेन अपि सर्वे वयम् उपकृताः, छात्राः उपकृताः। यथा प्रीतिमहोदयया उक्तं यत् सुनेलिमहोदयया अपि मार्गदर्शनं कृतं यत् श्रीहर्षचरितस्य पुनः अवशिष्टं कङ्कं विषयम् आधारीकृत्य अनुसन्धातारः यत् बहूनां विश्वविद्यालयानां पक्षतः नैषधचरितम् आधारीकृत्य अनुसन्धानं सञ्जातं। श्रीजगन्नाथसंस्कृतविश्वविद्यालयपक्षतः अपि शोधकार्यं नैषधीयचरितम् आधारीकृत्य सम्पन्नं। तत् शोधकार्यं तुलनात्मकम् आसीत्। सापि एका धारा श्रीहर्षस्य नैषधीयचरितं तथा नैषधीयचरितेन सार्धं प्रादेशिकसाहित्यस्य तुलनात्मकम् अध्ययनम्। अस्माकम् उत्कलप्रदेशे नैषधीयचरितस्य रचनानन्तरम् एकः महान् उत्कलीयः कविः, सः भवति अस्माकम् उपेन्द्रभञ्जः, कविसम्राट् उपेन्द्रभञ्जः। अत्र मेहर्महोदयाः विद्यन्ते। गङ्गाधरमेहर्महोदयस्य तपस्विनीकाव्यस्य अनुवादः मेहर्महोदयैः कृतः। मेहर्महोदयैः अपि गङ्गाधरसाहित्येन सार्धम् अस्माकं कालिदाससाहित्यस्य वा संस्कृतसाहित्यस्य तुलनात्मकम् अध्ययनं कृतम्। सम्प्रति इण्टर्डिसिप्लिनारि वा कम्पेरिटिव् स्टडि एतदपि आवश्यकं भवति। अतः उपेन्द्रभञ्जमहोदय श्रीहर्षयोः तुलनात्मकम् अध्ययनम् श्रीजगन्नाथसंस्कृतविश्वविद्यालये अस्माभिः एव कारितम्, अनुसन्धानं कारितम्। इयमपि एका दिशा विद्यते याम् आधारीकृत्य सर्वे प्रदेशस्य छात्राः कुतः प्रादेशिकसाहित्यस्य उपरि अस्माकं संस्कृतवाङ्मयस्य महान् प्रभावः विद्यते। कदाचित् तम् अनुसृत्य लिखन्ति, कदाचित् तां धाराम् अतिरिच्य अपि नूतनतया अपि प्रादेशिककवयः स्वकार्याणि विरचयन्ति, स्वस्वग्रन्थान् अपि विरचयन्ति। सा अपि एका धारा विद्यते। अतः अस्माभिः श्रुतं तत्त्वमूलकं तथ्यमूलकं, किन्तु उभयोः समन्वयात्मकं सुमधुरं संयोजनं प्रीतिपुजारा महोदयया एव कृतं। तदर्थम् अस्माकं त्रयः एव अद्य साधुवादारः। तथ्यतथ्ययोः मिलनात्मकं समन्वयात्मकं संयोजनं कथं कर्तुं पार्यते, कथं कर्तुं शक्यते, तदत्र उपस्थिताः सर्वे एव जानन्तु। पुनः बुद्धेश्वरः यः कर्णधारः भवति तेन तु महती सूचना प्रदत्ता, व्यापकरूपेण विस्तरतः एव विस्तृततया सूचना प्रदत्ता। अस्माकं प्रमोदचन्द्रमिश्रमहोदयाः ते आलङ्कारिकाः, ते समीक्षकाः, काव्यतत्त्वमीमांसकाः, ते कवयः, ते कवितायाः माधुर्यं जानन्ति, कवितायाः समीक्षायाः अपि दिशामपि ते जानन्ति। उभयम् आधारीकृत्य तेषां स्वागतभाषणमपि अस्माकं कृते सर्वेषां लाभदायकम् आसीत्। एकवारं धन्यवादं समर्पयामि सुनीलिदेई महोदयाय यत् तया बहु सङ्ग्रहः कृतः। भगवान् भवत्याः मङ्गलं करोतु। अत्र ये उपस्थिताः सन्ति ते सर्वे व्यासश्रीपरिवारेण सार्धं संयुक्ताः, येऽपि अयुक्ताः वितयामि ते सर्वे परोक्षेण एव संयुक्ताः अस्माभिः सार्धम्। अतः सर्वेषां कृते भगवान् व्यासः
व्यासस्तु भगवान स्वयं अस्माकं कृते अचतुर्वदनो ब्रह्मा द्विबाहुर अपरो हरिः अवारण शंभु भगवान बादरायण सह बादरायण ब्रह्म सूत्रकार। अतः हाँ एकाम सूचनामपि सुनेलि देई महोदया यः कृते कथयामि। श्री अर्षस्य नैषधीय चरितम् अलंकारिक दृष्ट्या काव्यिक दृष्ट्या यथा महत्वपूर्णं भवति तथा दार्शनिक दृष्ट्या अपि मेयर महोदयेन अपि अहम् चिन्तयामि भवतां मेयर महोदयानां शोधकार्यं दार्शनिक दृष्ट्या एव संजातम्। अहम् न जाने तारादत्त महोदयेन अपि काशी हिंदू विश्वविद्यालय पक्षतः तद विषये अपि अनुसंधानं कृतं। भवन्तः सर्वे योग्यतमाः एव आधार पुरुषाः। कुतः खंडन खंड खाद्यस्य रचयिता भवति श्रीहर्षः अद्वैत वेदांतस्य महान प्रवर्तकः। तथापि सर्वेषां दर्शनानाम् उल्लेखः श्रीहर्षचरिते एव श्रीहर्षस्य नैषधीय चरिते एव विद्यते। अतः तुलनात्मक दृष्ट्या पुनः विभिन्न दृष्ट्या अपरः एकः अपि गुरुत्वपूर्णः अंशः अस्ति यत् ऐतिहासिकाः कथयन्ति श्रीहर्षः उत्कल्याः तदर्थं ते बहूनि प्रमाणानि प्रददति। एकं विशिष्टं प्रमाणं भवति ज पुरुषोत्तम धाम्नि भगवतः जगन्नाथस्य ज्येष्ठमासस्य पूर्णिमायां स्नान पूर्णिमायां जा स्नान यात्रा अनुष्ठीयते तस्या स्नान यात्रायाः वर्णनं श्रीहर्षस्य नैषधीय चरित महाकाव्ये विद्यते। लोहड़ी शब्दस्य ध्वनेः एव प्रयोगः बारं बारं क्रियते जः शब्दः विशेषतया उत्कल प्रदेशस्य एव मौलिकः ध्वनिः भवति। एवं प्रकारेण अन्यानि अपि बहूनि नलवनस्य यत् वर्णनं नलवनस्य यत् वर्णनं कृतं तत्तु समग्र भारतवर्षे वा विश्वस्मिन् अपि विश्वे ब्लाक लागुन इति नामना कथिताया चिलिकायाः अभ्यंतरे यत् नलवनं विद्यते यत्र साइबेरियन पक्षिणः प्रतिवर्षमेव आगच्छन्ति तस्य वनस्य विषये अपि नल इति तदा द्विधा श्लेषाकारेण श्रीहर्षः कथयति तदा नलवनस्य अपि वर्णनम्। एवं प्रकारेण बहूनि प्रमाणानि अचत्तानि प्रमाणानि आधारीकृत्य उत्कल प्रदेशस्य वैशिष्ट्यं सामाजिकं सांस्कृतिकं आध्यात्मिकं वैशिष्ट्यं आधारीकृत्य गवेषणा कृता क्रियते करिष्यते च। भवतु अत्र सर्वे उपस्थिताः ज्ञानरञ्जनः अपि दृश्यते अपरे अपि दृश्यमानाः सन्ति। अद्य मम तु आसीत् इंटरनेशनल थियोसोफिकल सोसाइटी 9th इंटरनेशनल कॉन्फ्रेंस तत् उद्घाटनार्थम् अहं गतवान् मार्गे आगच्छन् आसम्। एतदर्थं भवद्भिः सार्धम् अहं यद्यपि संयुक्तः नासम् तथापि विजुक्तः वा अजुक्तः अपि नासम्। अहं कथयामि व्यासश्री परिवारेण सार्धं न कोऽपि अजुक्तः वा विजुक्तः भवितुं न शक्नोति। अतः अहं सम्प्रति यथा संयुक्तः भवामि तथा संयुक्तः नाभवम् तस्मिन् समये दुःखितोऽस्मि। पुनरेकवारं भवद्भ्यः सर्वेभ्यः अहं कृतज्ञतां विनिवेदयामि। ये ज्येष्ठाः विद्यन्ते तेभ्यः वारं वारं नमो नमः। ये कनिष्ठाः अनुसन्धातारः विद्यार्थिनः कनिष्ठाः अध्यापकाः ज्येष्ठाः अध्यापकाः सर्वेभ्यः अहं शुभकामनाः शुभाशीर्वादं सर्वेषां कृते प्रयच्छामि। सर्वेषां सहयोगेन अयं कार्यक्रमः यथा सुनेलि द्वारा उक्तं न केवलं शतं व्याख्यानानाम् आयोजनम् अस्माभिः कर्तव्यं सहस्र व्याख्यानानाम् अपि आयोजनं गिनीस् बुक् आफ् रेकॉर्ड मध्ये अपि एतत् स्थानितं भवेत् भविष्यति अपि। शतं व्याख्यानानां समाप्तेः अनन्तरम् अस्माभिः यः शिवसङ्कल्पः गृहीतः यत् करोनायाः अवसारणं भविष्यति मयूरशतकस्य रचनानन्तरं यथा कुष्ठरोगस्य अपसारणं सञ्जातं तथैव भगवतः सूर्यदेवस्य कृपया करोनायाः सम्प्रति अपसारणं जातं।
शास्त्रस्यायं प्रभावः ज्ञानस्य प्रभावः तत्त्वस्य प्रभावः तथ्यस्यायं प्रभावः सूर्यदेवस्य एव प्रभावः भगवतः शंकरस्य एव प्रभावः भवतु भवन्तः सुदूर गुर्जर प्रदेशतः प्रीतिपुजारा महोदया सा कवयित्री तस्या संयोजना अतीव मधुमयी भवति अतीव सरसम सुंदरम सावलिणम संयोजनम आउ अन्ये अपि अत्र आगच्छन्ति सर्वे क्रमशः संयुक्ताः भवन्तु शास्त्राणां प्रचारः भवतु शास्त्र तत्त्वस्य प्रसारः भवतु तेन महान् उपकारः भविष्यति अस्माकं भारतीय ज्ञान विज्ञान प्रजुक्ति विद्यायाः परम्परा सा प्राचीना परम्परा एव समुद्घाटिता सति आधुनिक परम्परया सार्धं मिलिता भूत्वा एव समाजस्य महत्वपूर्णं कल्याणम् अवश्यं साधयिष्यति इत्यत्र नास्ति संशयः पुनरेकवारं सर्वेभ्यः मम हार्दिकीं कृतज्ञतां विनिवेद्य विरमामि विस्तरात् धन्यवादाः नमस्काराः धन्यवादाः गुरुवर्यः संस्कृत महाकाव्य विषये अधुनापि कासां दिशि गवेषणायाः अवकाशः भवति तद् आचार्यवर्येभ्यः सम्यक् वर्णितं कथं दार्शनिकं दृष्ट्या अस्य महाकाव्यस्य अध्ययनं करणीयं शक्यते तदपि उक्तवान् गुरुवर्येभ्यः भूरि भूरि धन्यवादः महाभागः कृतकृत्याः वयं भवतः प्रेरणावचोभिः भवतः उपस्थितिरेव सर्वदेव अस्माकं कृते प्रेरणादायिनी वर्तते पुनरेकवारं प्रणतितपुरस्सरः नमो वाकं प्रशास्य मत्कार्तज्ञतां विनिवेदयामि अधुना हरे कृष्ण मेहर महाभागान् अहं प्रार्थये यत् प्रास्ताविकम् उपस्थापयितुं सभाम् इमाम् अनुगृह्णन्तु मेहर महाभागः वर्तन्ते मन्ये पूर्वं न संयुक्त आसन् ते श्रूयते मम वचनम् उचितं श्रोतुं शक्यते श्रोतुं शक्यते मम वक्तव्यम् अपूर्णम् आसीत् समयः स्वल्पः तथापि किञ्चित् वक्तुम् इच्छामि सर्वेभ्यो नमो नमः नैषधचरित महाकाव्य विषये बहुधा वर्णितम् आलोचकैः अस्माकं कुलपतिवर्यैः प्रोफेसर् सदपति महोदये विशदरूपेण आलोचितं वर्णितं सम्प्रति वक्तुं विशेषः समयः अतः किञ्चित् वक्तुम् इच्छामि यदा विश्वविद्यालये तत्समये वर्षे 77 स्नातकोत्तर श्रेणी मया उत्तीर्णा ततः शोधप्रकल्पः मया निप्रारब्धः यदा मया नैषधचरित महाकाव्यस्य दार्शनिकतत्त्वस्य उपरि मम प्रकल्पः आरब्धः कति संख्यकः ग्रन्थः तत्र आसीत् परन्तु मया ज्ञातम् सप्त विरलग्रन्थः तत्र प्रथमरूपेण श्रीहर्षधीयचरितम् आङ्ग्लायां विद्यते डाक्टर् अरुणोदय नटवरलाल जानी महोदयेन ग्रन्थः प्रणीतः एम् एस् इन् बरोडा पञ्च 1957 प्रकाशितः ग्रन्थः प्रकाशितः पुनः अलाहाबाद प्रोफेसर् चरणप्रसाद शुक्लमहोदयेन शोधग्रन्थः लिखितः नैषधशीलन् हिन्दी भाषायां मुख्यरूपेण आधारग्रन्थरूपेण प्रायः पुनरात्मकम् अध्ययनं मयापि रेफरेन्स् रूपेण तत्र प्रदत्तः सः आङ्ग्लभाषायाम् अनुवादः विद्यते नैषधचरित श्रीहर्ष प्रोफेसर् कृष्णकान्त हेण्डिक् अनुवादः कृतः सः अपि विरलग्रन्थः डेकान् कालेज् पुना द्वारा प्रकाशितः सः नैषधचरित चर्चा
इति क्षुद्र ग्रंथ पंडित महावीर प्रसाद द्विवेदी महोदय लिखित गंगा पुस्तक माला कार्यालय लखनऊ तः प्रकाशित अस्ति। एवं रूपेण मम इति मध्ये बहवः ग्रंथाः प्रकाशिताः तथा प्रकल्पाः अपि नीताः आसीत्। निश्चित रूपेण शोधालेख प्रकाशिताः पति वर्येण प्रोफेसर जोस्टन तुलनात्मक अध्ययन मानो मयापि दीर्घ शोधालेखः लिखितः प्रकाशितः हेनन उपेन्द्र बोले बुधे प्रमोद कराये बहित्र पत्रिकायां बहित्र शोध पत्रिकायां मुखपत्र बहुर्वेभ्य मम तुलनात्मक अध्ययन कृत नैषधस्य तथा अस्माकं ओडिया साहित्यस्य वरेण्यस्य कवि सम्राट उपेन्द्र भंजस्य ग्रंथानां तुलनात्मक अध्ययन रूपेण हेन नैषध पराये उपेन्द्र बोले बुधे प्रमोद कराये स्वतंत्र रूपेण ग्रंथ अपि भविष्य प्रकाशित सुनेली मदन सुनेली महोदय भी बहु परिश्रम कृत विविध गवेषणा ग्रंथ विषय संग्रह निश्चित रूपेण परिश्रम कृत तया पुनश्च मया किंचित वक्तव्यम मया खंडन खंड खाद्यम इति विषय सब ग्रंथ विशेषतः दार्शनिक तत्व संबंधित मैं लिखित आंग्ल भाषायां रिफ्लेक्शंस इन द नैषध चरित मम गवेषणा ग्रंथ पुंथी पुस्तक कलिकता द्वारा प्रकाशित आंतर्जातिक स्तरे प्रसारित विश्वविद्यालय विदेशीय विश्वविद्यालय ग्रंथागारे स विद्यते स ग्रंथ अद्यापि प्रदर्श्यते। खंडन खंडम खाद्य इति ग्रंथस्य मम तत्र उद्धृति ही अपि प्रदत्ता मम ग्रंथे दार्शनिक परिशीलने ग्रंथे नैषध चरित आंग्ल भाषायां मया शोध प्रकल्पः तत्र नीतः। आंग्ल भाषायां कथम तत्र प्रणीतः इति प्रश्ने संप्रति मया उच्यते तस्मिन् समये विशेषतः यद्यपि संस्कृत भाषायां कर्तुं शक्यते हिंदी भाषायां अपि शक्यं कर्तते परंतु तत्र विशेष प्रसारण हेतु विशेष प्रसारण कारण मम गुरुवर्यैः डॉक्टर कृष्णकांत चट्टोपाध्याय लिख आंग्ल भाषा गवेषणा ग्रंथ लिखी विशेष देशीय गवेषकाणां कृते अपि सहायतां करिष्यति स ग्रंथ इति पुनः जानी जानी पुस्तकानि निश्चरूपेण सर्वे जानते एव किञ्चित् अत्र वक्तव्यं व्याकरण दृष्ट्या अपि शोधग्रन्थः कृतः इति मया श्रुतः तु ऐतिहासिक शैली गवेषणा अद्यापि न कृता इति अहं मन्ये पूर्णविषय गवेषणा अपि कम्यते पुनश्च धर्मशास्त्र विषयिणी गवेषणा अपि कम्यते। बहु वर्षेभ्यः पूर्वं श्री जगन्नाथ संस्कृत विश्वविद्यालये सम्मेलने जातीय सम्मेलने मया शोध लेखः प्रस्तुतः परिवेशितः नैषध चरिते धर्मशास्त्रीय अध्ययनम् प्रकाशितः श्री जगन्नाथ संस्कृत विश्वविद्यालय पुरीतः धर्मशास्त्र विभाग पक्षतः प्रकाशित नैषध चरित महाकाव्य धर्मशास्त्रीय प्रतिफलम इति मम शोधलेखः अपि प्रकाशित अद्यपि विद्यते। पुनः धर्मशास्त्र विषयेण विस्तृत गवेषणा कामते तत्र मम दीर्घ शोधलेखः यद्यपि प्रकाशित परन्तु दीर्घत्व रूपेण विशद रूपेण तस्य शोध प्रकाशते। पुनश्च परवर्तिनी समय अनेक गवेषणा सम्प्रति प्रचलन्ति पुनः मम अनुभूति विषये किञ्चित् समुपस्थापितम् न्यायग्रह ग्रंथिले तर्केवा मयि संविधातरि समम लीलायते भारती
सज्जा वास्तु मृदु तरच्छदवती दर्भांकुरे रास्त्रु अतः तर्कशास्त्र विषये अच्छी दक्षता आसीत् महाकवे हर्षस्य तथा सहिर वस्तुनि साहित्य अपि आसीत् ज्ञातसारेण एव तस्य ग्रंथः जटिलः कृतः तेन खंडन खंड कव्य खंडन खंड खाद्य ग्रंथस्य चतुर्थ परिच्छेदे अपि कविना उक्तमस्ति ग्रंथ ग्रंथिरिह क्वचित् क्वचिदपि न्यासी प्रयत्नान मया प्राज्ञं मन्यमना हठेन पठिति मास्मिन् खलः खेलतु श्रद्धा राद्ध गुरु स्वतिक कृत दृढ ग्रंथि समासादयत् त्वेतत् काव्य रसुर्मि मज्जन सुख व्यास जनम सज्जन अतः नैषद काव्य वत् खंडन खंड खाद्यम अपि निश्चित रूपेण गवेषणायाः विषयः परन्तु तस्य ग्रंथस्य कृते निश्चित रूपेण बहुशास्त्रज्ञतायाः आवश्यकता विद्यते कठिनतायाः परिश्रमस्य आवश्यकता विद्यते सांप्रतिक युगे सांप्रतिक आधुनिक युगे यदि क्रियते खंडन खाद्य विषये अपि यदि गवेषणा क्रियते निश्चित रूपेण स्वागतं कुर्मः मम पुनः एका अनुभूति विद्यते शेष पर्याय अंतिमे पर्याय कयामि समय स्वल्प यदा मया गवेषणा प्रारब्ध काशी हिंदू विश्वविद्यालय तदा मया परिलक्षित कुमार संभव काव्य पंचम सर्गे कालिदासस्य यथा महादेवस्य बटोरूप महादेवस्य पार्वत्याः च कथोपकथनं विद्यते तथा नैषधचरितस्य नवम सर्गे अपि नल छद्म देवदूत छद्म छद्म नलस्य देवदूत रूपस्य छद्म नलस्य तथा राजकुमार्याः दमयन्त्याः कथोपकथनं विद्यते तत्र तुलनात्मकं अध्ययनं विद्यते मम ईदृशी स्पृहा जाता ईदृशः अनुरागः संजातः ईदृशी उद्वेलनं जातं तस्मिन् समये मया गवेषणा मध्ये गवेषणा कालेपि नवम सर्गस्य मया पद्यानुवादः कृतः सम्प्रति पद्यानुवादः वर्तिका पत्रिकायां बहु पूर्वम् एव प्रकाश पुस्तक रूपेण प्रकाश्यते पद्यद्वयम् उपस्थापयामि जितं जितं तत् खलुपाश पाणिना विनान लंबारी यदि प्रवेक्षसि तदा त्वदाख्यान बहिरप्यसूनसौ पयः पतिर् वक्षति वक्षते तरां मम पद्यानुवादे ईदृश तत्र यदा पदलालिकां विद्यते मम ओडिया पद्यानुवादे अपि स्वकीय पद्यानुवादः तत्र विद्यते स्वकीय पदलालिक्यं विद्यते जितं जितं तत् खलुपाश पाणिना विना नलम्बारी यदि प्रवेक्षति तदा त्वदाख्यान बहिरप्यसूनसौ पयोः पतिर्वक्षते वक्षते तराम् नल विना यदि निरे परवेशी झसिव यदि निराशे निश्चय तुमे गमिव बारिश वरुण देवता पास अथये निश्चय तुमे गमिव बारिश वरुण एकं दार्शनिक पदं संस्थापयितुम् इच्छामि मुनिर् जथामान मथ प्रबोधवान् प्रकाशयन्तं समसाबुध्यत अपि प्रपन्नां प्रकृतिं विलोक्यताम् संस्कारतया सृजद्यः अत्र अनुपस्थिते कविना नलः मम अनुवादः चेतापैसे रेशताप हेवारु मोह दिले मुहि अपार देखिले बेजी संति निज अद्य दशा पूर्व दुत्य प्रथम गुणी स्वगत भासिले पुण्य धारणे स्वयं प्रकाश ब्रह्म परम चिन्हि परि आपणे पूर्व लब्ध संस्कार वशे सुज्ञानी सहि सब विपति भिन्न रूपिणी अविद्या जानी व्यक्त करै चिदुक्ति व्यक्त करै चिदुक्ति समय स्वल्प मया किंचित वक्तव्यम समुपस्थ भवतां कृते हार्दिकम् अभिनन्दनं ज्ञापयामि निश्चित रूपेण एवं भूता व्याख्यानमाला
तदैव कम्यते सर्वेषां कृते मम हार्दाभिनन्दनानि माननीय आदरणीय प्रीति पुजारा संयोजक निश्चय रूपेण धन्यवाद श्रद्धेय कविवर डॉक्टर बुद्धेश्वर षडंगी महोदय निश्चित रूपेण मम श्रद्धेय मम निश्चित रूपेण ते अपि धन्यवाद धन्यवाद अर्हन्ति अन्ये सर्वे ये विद्वांस अत्र समुपस्थिताः विद्यन्ते सर्वेषां कृते निश्चित रूपेण अहम् कृतज्ञतां प्रकाशयामि धन्यवादं ज्ञापयामि नैकशः प्रणामम् अपि निवेदयामि नैकशः धन्यवादाः समर्प्यन्ते हरे कृष्ण मेहर महाभागेभ्यः भवतः वाग्मितया सारस्वतम् तत्त्वम् उद्घाटितम् मानसकन्दरा आन्दोलिता सुरभारती समुपासकः धन्यः वयम् अतीव संक्षिप्ततया नैषधचरित महाकाव्यस्य मूल्यांकनं कृतं वयं पुनः कदाचित् भवतः पूर्णं व्याख्यानं श्रोष्यामः इति आयोजकान् अहं निवेदयामि अधुना प्रीतिपूजरा महोदय ए पंच शोधपद निबंधः सन्ति केवलं नाम कथयामि नैषधीय चरित महाकाव्ये ध्वनि विमर्शः नैषधीय चरित्रे औचित्य निर्वाह समीक्षा नैषधीय चरित महाकाव्ये तिङ्गन्त पदानाम् अध्ययनम् नैषधीय चरित महाकाव्यस्य भाषिक अध्ययनम् नैषधीय चरित महाकाव्यस्य शास्त्रीय सौन्दर्यम् नैषधीय चरित महाकाव्ये आख्यानानां समीक्षात्मक अध्ययनम् एतत्तु मया न उक्तम् बहु शोभनम् अधुना अन्तिमं सोपानं प्रति वयं सरिष्यामः कार्यक्रमस्य अन्तिमं सोपानं प्रति धन्यवाद ज्ञापनाय पुनः अहमेव आदिष्टा सति तत् कार्यमपि पूर्णतां व्रजेत् महोदय उद्देश्वर षडङ्गी महाभाग सुरभारती समाराधनैक व्रतिभ्यः हरे कृष्ण शतपथि महाभागेभ्यः गुरुचरणेभ्यः कृतवेदित्वं समर्प्यन्ते ये अध्यक्षीय प्रवचनेन आशीर्वचोभिश्च अस्माकं दिशानिर्देशं कृतवन्तः भवतः व्याख्यान पादपस्य मधुरमधुराम छायाम् आश्रित्य धन्यः वयं सुरभारती समुपासकाः विद्वद्वर्येभ्यः आचार्य डाक्टर् प्रमोद चन्द्र मिश्र वर्या भागान् मिश्र वर्यान् अहं सानन्दम् आभारं प्रकटयामि येषां सुमधुरेण ललितेन मनोहलादकेन च स्वागत भाषणेन समग्रा सभा यथा सम्मोहिता पुनश्च संस्कृत समाराधनैक व्रतिभ्यः संस्कृत गीतकारेभ्यः संस्कृति उपासकेभ्यः विद्वद्वर्येभ्यः हरे कृष्ण महेर महाभागेभ्यः कृतज्ञतां निवेदयामि यैः सम्यक्तया कार्यक्रमस्य प्रस्तावना समुपस्थिता अद्य दिनस्य व्याख्यानकर्त्री डाक्टर् सुनेली देयी महाभागान् प्रति कृतवेदित्वम् अहं निवेदयामि यैः नैषधीय चरित महाकाव्यस्य रसपानेन सहृदय हृदयम् आनन्दितं कृतम् अन्ते संस्कृत संरक्षणाय कटिबद्धेभ्य संयोजकेभ्य उद्देश्वर षडङ्गी वर्येभ्य धन्यवादः समर्प्यन्ते येषां सातत्यपूर्णेन सहयोगेन अथाक परिश्रमेण च कार्यक्रमो अयं साफल्यं प्राप्नोत् अन्ते कार्यक्रमम् इमं द्रष्टुम् आभासीय पटले ये श्रोतारः विद्वांसः छात्राः अस्माभिः साकं संवेताः सन्ति तान् सर्वान् प्रति सानन्दम् आभारं प्रकटयामि यतोहि तेषाम् उपस्थितिं विना शून्या इमा समस्ता सभा पुनः प्रत्यक्षं वा परोक्षरूपेण ये हि केऽपि कार्यक्रमेऽस्मिन् अवदानं प्रदत्तं तेषां सर्वेषाम् अन्तःकरणेन ऋण स्वीकारम् अहं करोमि सानन्दम् आभारं च प्रकटयामि नमो नमः इति शम् अस्तु इति रचन्ति ततः पूर्वमेव अस्माकम् उद्घोषणं बहु शोभनम् एव कार्यक्रमः बहु शोभनः प्रचलति आगामिनि भानुवासरे रघुवंशकाल लघुत्रयी मध्ये रघुवंश आगच्छति एतदर्थं रघुवंश महाकाव्यस्य उपरि चर्चा भविष्यति तत्रापि या गवेषणधारा तां वयं श्रोष्यामः विद्वांसः आगमिष्यन्ति इदानीं शान्तिमन्त्रम् उपस्थापयिष्यन्ति महर्षि व्यासदेव राष्ट्रिय प्राच्यविद्या गवेषणाकेन्द्रस्य महामान्यः निर्देशकाः गुरुकुल संस्कृत महाविद्यालयस्य मान्यः अध्यक्षः उमाकान्त पण्डावर्यः श्री गुरुभ्यो नमः हरिः ओम् ओम देहो शान्तिः अन्तरिक्षं शान्तिः पृथिवी शान्तिः आपः शान्तिः
ओ तदया शांति भी वनस्पतय शांति ही विश्वे देवा शांति ही ब्रह्मा शांति ही सर्वं शांति ही शांति रेव शांति सामा शांति रेधि ओम शांति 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 ओम सर्वेभ्यो नमो नमः।